दशकम् 65 गोपीनां भगवत् समीपगमनं मोक्षाब्धिरागम्। गोपीजनाय कथितं नियमावसाने गोपीजनाय कथितं नियमावसाने मारोत्सवं त्वमत साधयितुं प्रवृत्तः मारोत्सवं त्वमत साधयितुं प्रवृत्तः सान्द्रेण चान्द्र महसा शिशिरीकृताशे सान्द्रेण चान्द्र महसा शिशिरीकृताशे प्रापूरयो मुरळिकां यमुनावनान्ते प्रापूरयो मुरळिकां यमुनावनान्ते गोपीजनाय कथितं नियमावसाने मारोत्सवं त्वमत साधयितुं प्रवृत्तः सान्द्रेण चान्द्रमहसा शिशिरीकृताशे प्रापूरयो मुरळिकां यमुनावनान्ते सम्मूर्छनाभिरुदितस्वरमण्डलाभिः सम्मूर्छनाभिरुदितस्वरमण्डलाभिः सम्मूर्छयन्तमखिलं भुवनान्तरालं सम्मूर्छयन्तमखिलं भुवनान्तरालं त्वद्वेणुनादमुपकर्ण्य विभो तरुण्यः त्वद्वेणुनादमुपकर्ण्य विभो तरुण्यः तत्तादृशं कमपि चित्तविमोहमापुः तत्तादृशं कमपि चित्तविमोहमापुः सम्मूर्छनाभिरुदितस्वरमण्डलाभिः सम्मूर्छयन्तमखिलं भुवनान्तरालं त्वद्वेणुनादमुपकर्ण्य विभो तरुण्यः तत्तादृशं कमपि चित्तविमोहमापुः तागेहकृत्य निरतास्तनयः प्रशक्ताः तागेहकृत्य निरतास्तनयः प्रशक्ताः कान्तोपसेवनपराश्च सरोरुहाक्ष्यो कान्तोपसेवनपराश्च सरोरुहाक्ष्यो सर्वं विसृज्य मुरळीरवमोहितास्ते सर्वं विसृज्य मुरळीरवमोहितास्ते कान्तारदेशमयिकान्ततनो समेताः कान्तारदेशमयिकान्ततनो समेताः तागेहकृत्य निरतास्तनयः प्रशक्ताः कान्तोपसेवनपराश्च सरोरुहाक्ष्यो सर्वं विसृज्य मुरळीरवमोहितास्ते कान्तारदेशमयिकान्ततनो समेताः काश्चिन्निजाङ्गपरिभूषणमाददान काश्चिन्निजाङ्गपरिभूषणमाददान वेणुप्रणादमुपकर्ण्य कृतार्धभूषाः वेणुप्रणादमुपकर्ण्य कृतार्थभूषाः त्वामागता ननु तथैव विभूषिताभ्यो त्वामागता ननु तथैव विभूषिताभ्यो तायेव संरुचिरे तव लोचनाय तायेव संरुचिरे तव लोचनाय काश्चिन्निजाङ्गपरिभूषणमादधान वेणुं प्रणादमुपकर्ण्य कृतार्धभूषाः त्वामागता ननु तथैव विभूषिताभ्यो तायेव संरुचिरे तव लोचनाय हारं निदम्बभुवि काचन धारयन्ति हारं निदम्बभुवि काचन धारयन्ति काञ्चीं च कण्ठभुवि देव समागता त्वां काञ्चीं च कण्ठभुवि देव समागता त्वां हारित्वमात्मजगनस्य मुकुन्द तुभ्यं हारित्वमात्मजगनस्य मुकुन्द तुभ्यं व्यक्तं बभाष इव मुग्धमुखी विशेषात् व्यक्तं बभाष इव मुग्धमुखी विशेषात् हारं निदम्बभुवि काचन धारयन्ति काञ्चीं च कण्ठभुवि देव समागता त्वां हारित्वमात्मजगनस्य मुकुन्द तुभ्यं व्यक्तं बभाष इव मुग्धमुखी विशेषात् काचित् कुचे पुनरसज्जित कञ्चुलीका काचित् कुचे पुनरसज्जित कञ्चुलीका व्यामोगतः परवधूभिरलक्ष्यमाणा व्यामोगतः परवधूभिरलक्ष्यमाणा त्वामाययो निरुपम प्रणयाति भार त्वामाययो निरुपम प्रणयाति भार राज्याभिषेकविदये कलशीधरेव राज्याभिषेकविदये कलशीधरेव
काचित् कुचे पुनरसज्जितकञ्चुलीका व्यामोगतः परवधूभिरलक्ष्यमाणा त्वामाययौ निरुपमप्रणयातिभार राज्याभिषेकविधये कलशीधरेव काश्चित् गृहात् किल निरेतुमपारयन्त्यो काश्चित् गृहात् किल निरेतुमपारयन्त्यो त्वामेव देवहृदये सुदृढं विभाव्य त्वामेव देवहृदये सुदृढं विभाव्य देहं विदूय परचित्सुखरूपमेकं देहं विदूय परचित्सुखरूपमेकं त्वामाविशन् परमिमाननुधन्यधन्याः त्वामाविशन् परमिमाननुधन्यधन्याः काश्चित् गृहात् किल निरेतुमपारयन्त्यो त्वामेव देवहृदये सुदृढं विभाव्य देहं विदूय परचित्सुखरूपमेकं त्वामाविशन् परमिमाननुधन्यधन्याः जारात्मना न परमात्मतया स्मरन्त्यो जारात्मना न परमात्मतया स्मरन्त्यो नार्यो गताः परमहंसगतिं क्षणेन नार्यो गताः परमहंसगतिं क्षणेन तं त्वां प्रकाश परमात्मतनुं कथञ्चित् तं त्वां प्रकाश परमात्मतनुं कथञ्चित् चित्ते वहन्नमृतम् अश्रममश्नुवीय चित्ते वहन्नमृतम् अश्रममश्नुवीय जारात्मना न परमात्मतया स्मरन्त्यो नार्यो गताः परमहंसगतिं क्षणेन तं त्वां प्रकाश परमात्मतनुं कथञ्चित् चित्ते वहन्नमृतमश्रमम् अश्नुवीय अभ्यागताभिरभितो व्रजसुन्दरीभिः अभ्यागताभिरभितो व्रजसुन्दरीभिः मुग्धस्मितात्रवदनः करुणावलोकी मुग्धस्मितात्रवदनः करुणाविलोकी मुग्धस्मितात्रवदनः करुणावलोकी निस्सीमकान्तिजलधिस्त्वम् अवेक्ष्यमाणो निस्सीमकान्तिजलधिस्त्वमवेक्ष्यमाणो विश्वैकहृदय मे पवनेशरोगान् विश्वैकहृदय मे पवनेशरोगान् अभ्यागताभिरभितो व्रजसुन्दरीभिः मुग्धस्मितात्रवदनो करुणावलोकी निस्सीमकान्तिजलधिस्त्वम् अवेक्ष्यमाणो विश्वैकहृदय मे पवनेशरोगान् श्रीहरये नमः।